श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशरक्षास्तोत्रम् मौलिं महेशपुत्रो व्याद्भालं पातु विनायकः
त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्ष्यतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यमलम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोऽस्नतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वा पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समयन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्तत्र संशयः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्ष्यं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवा दष्टद्रव्यं पयोघृतं यम यम काममधिध्यानं कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः श्रीगणपतिस्तोत्रम् नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगीश्वरूपिणे अनादये गणेशायादि मध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लम्बोदर नमोऽस्तु ते योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वां
सतां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो धन्याहं कृतकृत्याहं सफलो मे भवतो भवत् धन्यो मे जनको नाथ यया दृष्टो गजाननः एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा साश्रुयुक्ता बभूवाथ वाष्पकण्ठा युधिष्ठिर तामुवाच गणाधीशो वरं वृणुयथेप्सितं दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत् पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः धनधान्यादिसम्भूतं सुखं विन्दति मानवः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिदगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं
रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशरक्षास्तोत्रम्। मौलिं महेशपुत्रो व्याद्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यमलम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतो स्नतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वा पूज्य विघ्नपं राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समयन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्य समृद्धिः स्यात् तस्य नास्तत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्ष्यं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवा दष्टद्रव्यं पयोघृतं यम यम काममधिध्यानं कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। श्रीगणपतिस्तोत्रम्। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगीश्वरूपिणे अनादये गणेशायादि मध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय
विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः। ढुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लंबोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन। सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवतो भवत्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। साश्रुयुक्ता बभूवाथ वाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात। सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं।
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिदगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशरक्षास्तोत्रम् मौलिं महेशपुत्रो व्याद्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यमलम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोऽस्नतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वा पूज्य विघ्नपं राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समयन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्तत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्ष्यं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवा दष्टद्रव्यं पयोघृतं
यम यम काममधिध्यानं कुरुते कर्म किंचन तं तं सर्वमवाप्नोति वक्रतुंड प्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेश प्रसादतः। श्रीगणपति स्तोत्रम्। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगीश्वरूपिणे अनादये गणेशायादि मध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लंबोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवतो भवत् धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा साश्रुयुक्ता बभूवाथ वाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात।
त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशरक्षास्तोत्रम् मौलिं महेशपुत्रो व्याद्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्ष्यतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यमलम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो
दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतो स्नतः चतुरथी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमेर्दूर्वा पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समयन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्य समृद्धिः स्यात् तस्य नास्तत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्ष्यं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवा दष्टद्रव्यं पयोघृतं यम यम काममधिध्यानं कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। श्रीगणपतिस्तोत्रम्। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगीश्वरूपिणे अनादये गणेशायादि मध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवतो भवत् धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा साश्रुयुक्ता बभूवाथ वाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं
सुखं विन्दति मानवः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात। सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशरक्षास्तोत्रम्। मौलिं महेशपुत्रो व्याद्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे
शूर्पकर्णो वतु श्रुति हेरम्बो रक्ष्यतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यमलम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सक्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोऽस्नतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वा पूज्य विघ्नपं राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समयन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्तत्र संशयः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्ष्यं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवा दष्टद्रव्यं पयोघृतं यम यम काममधिध्यानं कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः श्रीगणपतिस्तोत्रम् नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगीश्वरूपिणे अनादये गणेशायादि मध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लम्बोदर नमोऽस्तु ते योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो
अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवतो भवत्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। साश्रुयुक्ता बभूवाथ वाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः।